आदस्य शब्दं पठितवन्तः तस्य पुनरावर्तनं कारयामि। प्रियदर्शिनी भगिनी, पठतु भगिनी। नमस्ते। ककारान्तक पुल्लिङ्गक अदस् शब्दः असौ अमु अमी अमुम अमु अमून अमुना अमुभ्याम अमीभिः अमुष्मै अमुभ्याम अमीभ्यक अमुष्मात् अमुभ्याम अमीभ्यक अमुष्य अमुयोः अमीषाम् अमुष्मिन् अमुयोः अमीषु। सम्यक् भगिनी, धन्यवादः। धन्यवादः। अग्रे चंद्रकला भगिनी, राम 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 भगिनी। राम राम राम। सकारान्तः स्त्रीलिङ्गः शब्दः असौ अमु अमूः अमूम् अमु अमूः अमुय अमुभ्याम् अमुभिः अमुष्यै अमुभ्याम् अमुभ्यः अमुष्याः अमुभ्याम् अमुभ्यः अमुष्याः अमुयोः अमूषाम् अमुष्याम् अमुयोः अमूषु। सम्यक् भगिनी, धन्यवादः। भगिनी, धन्यवादः। अदस् शब्दस्य अर्थं किं भगिनी? वयं यथा भवत् शब्दस्य प्रयोगं कुर्मः खलु, तद्वदेव अदस् शब्दस्य अपि उपयोगं कुर्मः। असौ गच्छति, बाली सा गच्छति इति यथा वदन्ति खलु, तद्वदेव भवति। असौ शब्दः अदस् शब्दस्य स्त्रीलिङ्गरूपाणि स्त्रीलिङ्गे, पुल्लिङ्गरूपाणि पुरुषाणां कृते। धन्यवादः। अग्रे निर्मला कृष्णन् भगिनी, नमस्ते भगिनी। नमस्ते भगिनी। सकारान्तः नपुंसलिङ्गः अदः शब्दः अदः अमु अमूनि अदः अमु अमूनि अमुना अमुभ्याम् अमीभिः अमुष्मै अमुभ्याम् अमीभ्यः अमुष्मात् अमुभ्याम् अमीभ्यः अमुष्य अमुयोः अमीषाम् अमुष्मिन् अमुयोः अमीषु। सम्यक् भगिनि, धन्यवादः। धन्यवादः। इदानीम् इदं शब्दं पठामः। यद्यपि तत्र पुस्तके न वर्तते, किमर्थं पाठयामि इत्युक्ते बहुत्र इदं शब्दस्य प्रयोगः पाठेषु अस्ति, अतः इदं शब्दमपि वयं पठामः। तेन अग्रेपि वयम् अन्यान् शब्दान् अपि अवगन्तुं शक्नुमः। रेणुका भगिनी, पाठयामि, अनुवदतु। राम राम राम। मकारान्तः पुल्लिङ्गः इदं शब्दः। मकारान्तः पुल्लिङ्गः इदं शब्दः। अयम् इमौ इमे। अयम् इमौ इमे। इमम् एनम् इमौ एनौ। इमान् एनान्। इमम् एनम् इमौ एनौ। इमान् एनान्। अनेन एनेन आभ्याम् एभिः। अनेन एनेन आभ्याम् एभिः।
अस्मै आभ्याम एभ्यः अस्मै आभ्याम एभ्यः अस्मात् आभ्याम एभ्यः अस्मात् आभ्याम एभ्यः अस्य अनयोः एनयोः एषाम् अस्य अनयोः एनयोः एषाम् अस्मिन् अनयोः एनयोः एषु अस्मिन् अनयोः एनयोः एषु सम्यक् भगिनि अग्रे धात्री श्रीधर भगिनी पुनः एकवारं पाठयामि मकारान्तः पुल्लिङ्गः इदं शब्दः मकारान्तः पुल्लिङ्गः इदं शब्दः एकवारमेव पर्याप्तम् अयम् इमौ इमे अयम् इमौ इमे इमम् एनम् इमौ एनौ इमान् एनान् इमम् एनम् इमौ एनौ इमान् एनान् अनेन एनेन आभ्याम् एभिः अनेन एनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः एनयोः एषाम् अस्य अनयोः एनयोः एषाम् अस्मिन् अनयोः एनयोः एषु अस्मिन् अनयोः एनयोः एषु धन्यवादः भगिनि धन्यवादः भगिनि एवमेव अयं बालकः प्रयोगं कथं करण प्रयोगः कथं भवेत् इति अयं बालकः इमौ बालकौ इमे बालकाः इमं बालकम् आह्वयतु अनेन सह गच्छामि अस्मै पुस्तकं ददातु अस्मात् भीतिः अस्ति अस्य नाम रमेशः यथा भवन्तः अस्मिन् उत्तमाः गुणाः सन्ति तच्छब्दस्य यथा उपयोगः भवति तद्वतेव इदं शब्दस्य पुल्लिङ्गे एवम् उपयोगं कर्तुं शक्नुमः तर्हि स्त्रीलिङ्गे कथं रूपाणि भवन्ति इति पठामः घनश्याम महोदय राम राम पाठयामि अनुवदतु मकारान्त स्त्रीलिङ्गः इदं शब्दः मकारान्तः स्त्रीलिङ्गः इदं शब्दः इयम् इमे इमाः इयम् इमे इमाः इमाम् एनाम् इमे एने इमाः एनाः इमाम् एनाम् इमे एने इमाः एनाः अनया एनया आभ्याम् आभिः अनया एनया आभ्याम् आभिः अस्यै आभ्याम् आभ्यः अस्य आभ्याम् आभ्यः अस्याः आभ्याम् आभ्यः अस्याः आभ्याम् आभ्यः अस्याः अनयोः एनयोः आसाम् अस्याः अनयोः एनयोः आसाम् अस्याम् अनयोः एनयोः आसु अस्याम् अनयोः एनयोः आसु धन्यवादः महोदय धन्यवादः अग्रे अन्नपूर्णा भगिनी
राम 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 भगिनी राम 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 मकारांत स्त्रीलिंगः इदं शब्दः मकारांत स्त्री मकारांतः स्त्रीलिंगः इदं शब्दः इयम् इमे इमाः इयम् इमे इमाः इमाम् एनाम् इमे एने इमाः एनाः इमाम् एनाम् इमे एने इमाः एनाः अनया एनया आभ्याम् आभिः अनया एनया आभ्याम् आभिः अस्यै आभ्याम् आभ्यः अस्यै आभ्याम् आभ्यः अस्याः आभ्याम् आभ्यः अस्याः आभ्याम् आभ्यः अस्याः अनयोः एनयोः आसाम् अस्याः अनयोः एनयोः आसाम् अस्याम् अनयोः एनयोः आसु अस्याम् अनयोः एनयोः आसु धन्यवादः सीतारामन महोदय राम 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 मकारान्तः नपुंसकलिङ्गः इदं शब्दः मकारान्तः नपुंसकलिङ्गः इदं शब्दः इदं इमे इमानि इदं इमे इमानि इदं एनत् इमे एने इमानि एनानि इदं एनत् इमे एने इमानि एनानि अनेन एनेन आभ्याम् एभिः अनेन एनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः एनयोः एषाम् अस्य अनयोः एनयोः एषाम् अस्मिन् अनयोः एनयोः एषु अस्मिन् अनयोः एनयोः एषु धन्यवादः महोदय धन्यवादः अत्र पुल्लिङ्गशब्दः पुनः नपुंसकलिङ्गशब्दः तृतीया विभक्तितः समानं भवति केवलं प्रथमा द्वितीया विभक्तौ भेदः अस्ति एतत् प्रायः तच्छब्दे एतत् शब्देपि समानं इत्युक्ते तृतीया विभक्तितः समानं प्रथमा द्वितीया विभक्तौ रूपाणि भिद्यन्ते एवम् अस्य शब्दस्य अभ्यासः करणीयः